अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पश्चिमबंगालराज्ये अद्य विधानसभा निर्वाचनमुद्दिश्य 15 मतदानकेन्द्रेषु पुनः स्यात् मतदानम्। पर्यवेक्षकाणाम् अथ सम्बद्धानाम् अधिकारिणां प्रतिवेदनानाम् अनन्तरं निर्वाचनायोगेन गृहीतः निर्णयः। तृणमूल कांग्रेस दलस्य याचिकामालक्ष्य शीर्षन्यायालये विशेषवादश्रवणमद्य। मतगणनायै केन्द्रप्रशासनस्य अथ केन्द्रीय PSU इत्येतस्य कर्मचारिणां नियुक्तिपरस्य निर्वाचनायोगस्य निर्णयसम्बद्धा अस्ति याचिका। आपत्काले स्वयमेव सञ्चालितं भविष्यति चलभाषयन्त्रम्। केन्द्रप्रशासनम् अद्य प्रभृति समारभते नवम सञ्चेतना सम्बद्धा तत्र सतर्कता प्रक्रिया। केन्द्रीय मन्त्री अमित शाहः अथ ज्योतिरादित्य सिन्धियाः कुर्यातां लोकार्पणम्। पश्चिम एशिया संघर्षे यथ अन्ताराष्ट्रियापणेषु ईन्धनाल्पता कारणेन मूल्येषु अपचितिः। पुनरपि देशे पेट्रोल डीजल वातीन्धनमूल्यानि सन्ति स्थिरानि। केन्द्रप्रशासनस्य सन्तुलितनीतिमाध्यमेन जनता प्राप्नुयात् सहायताम् इति अस्ति प्रयासः। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य नाटो समूहाय आघातपरः निर्णयः। जर्मनी देशतः 5,000 अमेरिकीय सैनिकानां प्रत्यावर्तनपरः आदेशः। ईरान विवादेन अथ चांसलर इत्येतस्य वक्तव्येन क्रुद्धः अभवत् संयुक्तराज्य अमेरिका देशः। क्रीडावार्तायां भारतीयदलस्य थॉमस कप बैडमिंटन प्रतियोगितायाः उपान्त्यचक्रे प्रवेशः। प्रागुपान्त्यचक्रे तावत् भारतेन चीनी ताइपे इत्येतद्दलं 3-0 इति अंकान्तरालेन पराजितम्। साम्प्रतं वार्ताः विस्तृतीकृताः। पश्चिमबंगालराज्ये अद्य 15 मतदानकेन्द्रेषु पुनर्मतदानं समायोजितं स्यात्। अत्र क्रमे मगराहाट पश्चिमविधानसभाक्षेत्रस्य 11 अथ डायमंड हार्बर विधानसभाक्षेत्रस्य 4 मतदानकेन्द्रेषु पुनः मतदानं समाचरितं स्यात्। द्वयोः अपि विधानसभाक्षेत्रयोः प्रातः 7 सायं 6 यावत् मतदानानि अनुष्ठितानि भवेयुः। अवधेयं यत् निर्वाचनायोगेन द्वितीयचरणान्तर्गतं समाचरिते मतदानावधौ द्वयोः विधानसभाक्षेत्रयोः त्रुटिघटनायाः अनन्तरं 15 मतदानकेन्द्रेषु पुनर्मतदानपरं निर्णयं गृहीतवान् अस्ति। तत्रैव पश्चिमैशिया संकटकारणेन अन्ताराष्ट्रियापणे ईन्धनमूल्यानि सततं समेधन्ते। पुनरपि देशे पेट्रोल डीजल वातीन्धनेषु च मूल्यानि स्थिरानि सन्ति। यद्यपि मे मासस्य प्रथमदिनाङ्कतः व्यावसायिकोपयोगार्थं प्रयुज्यमानानां वातीन्धनानां मूल्ये वृद्धिः कृतङ्गता अस्ति। सहैव कतिपयौद्योगिकक्षेत्रेषु अपि प्रयुज्यमानानां ऊर्जोत्पादानां मूल्येषु अपि संशोधनं कृतङ्गतम् अस्ति। पश्चिमबंगालराज्ये निर्वाचनं समाश्रित्य तृणमूल कांग्रेस दलपक्षतः प्रख्यापितायां याचिकायां सर्वोच्चन्यायालयः अस्य विशेषप्रकरणस्य वादश्रवणं कुर्यात्। प्रकरणमिदम् अस्ति यत् TMC इत्येतेन दलेन मतगणनायै केवलं केन्द्रप्रशासनस्य अथ केन्द्रगतानां PSU कर्मचारिणां चयनप्रक्रियायां निर्वाचनायोगस्य निर्णयविरुद्धं समाह्वानं प्रदत्तमस्ति। तावत् TMC इत्येतस्य दलस्य आपत्तिः इयमस्ति यत् राज्यप्रशासनस्य अथ राज्यगतस्य PSU इत्येतस्य कर्मचारिणः अस्यां प्रक्रियायां सम्मिलिताः नैव सन्ति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य चलदूरभाषाधारितायाः आपत्सञ्चारप्रणाल्याः शुभारम्भं कुर्यात्।
एतस्मिन् अवसरे सञ्चारमन्त्री ज्योतिरादित्य सिन्धिया इत्यसौ अपि उपस्थितः भवेत्। एषा प्रणाली दूरसञ्चारविभागद्वारा राष्ट्रियापत् प्रबन्धनप्राधिकरणस्य सहयोगेन विकसिता अस्ति। तावत् NDMA इत्येतेन टेलीमैटिक्स विकास केन्द्रद्वारा विकसितायाः एकीकृतायाः सञ्चेतनसम्बद्धायाः सतर्कता प्रक्रियायाः सफलतापूर्वकं सञ्चालनम् अभवत्। केन्द्रशासितप्रदेशस्य लद्दाखनगरस्य करगिल स्थले दुग्धोत्पादक्षेत्रम् इतोपि सुदृढं सञ्जातम्। तत्र हि केन्द्रीय गृह सहकारिता मंत्री अमित शाहः दुग्धोत्पादनसंयन्त्रस्य निर्माणाय गतदिने शिलान्यासं कृतवान्। एतत् संयन्त्रं प्रतिदिनं 10,000 लीटर् मितं दुग्धोत्पादनं करिष्यति। अमित शाहः कथितवान् यत् सहकारिता प्रारूपान्तर्गतं समारब्धेन एतेन उपक्रमेण कारगिल वासिनः मातृभगिन्यः आत्मनिर्भराः भविष्यन्ति। स्थानीय स्तरे आजीविकावसरवर्धनमपि भविष्यति। सहैव कृषकाणां वृत्त्यर्जनमपि सुदृढं स्यात्। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः प्रतिपादितवान् यत् लेह स्थले शीघ्रमेव 50,000 लीटर् क्षमता समन्वितम् आधुनिकं दुग्धोत्पादन संयंत्रं स्थापयिष्यते। मित्रों, हम लद्दाख में भी डेयरी की जो अवसंरचना है उसको हम आगे बढ़ाने जा रहे हैं और कारगिल में भी आगे बढ़ाने जा रहे हैं। लगभग लेह में आने वाले दिनों में 50,000 लीटर की क्षमता वाला, प्रतिदिन क्षमता वाला एक नया संयंत्र 70 करोड़ की लागत से हम जो लेह में लगाए, वो लेह में जो संभावनाएं बढ़ेगी इसका तो दोहन करेगा ही करेगा। अगर कारगिल में थोड़ा अभी लगाए संयंत्र से दूध बढ़ा तो वो लद्दाख अगर ले आकर प्रोसेस हो जाएगा। तत्रैव लद्दाख नगरे भगवतः बुद्धस्य पवित्रावशेष सम्बद्धम् एकम् अन्ताराष्ट्रियं प्रदर्शनीपरं कार्यक्रमं सम्बोधयन् केन्द्रीय गृहमन्त्री अमित शाहः गतदिने उक्तवान् यत् भगवान् बुद्धः निजावशेषत्वेन स्वयं हि अत्र उपस्थितः अस्ति। 75 वर्षेभ्यः प्राक् यदा भगवतः बुद्धस्य पवित्राः अवशेषाः समानीतं गताः आसन् तदा मार्गसुविधायाः अभावकारणात् अल्पसंख्यायामेव जनाः एतेषां दर्शनं कर्तुं समर्थाः आसन्। अमित शाहः सविशेषं प्रतिपादितवान् यत् वर्तमानसमये स्थितिः भिन्ना अस्ति। अतः लद्दाख करगिल वासिनः अनुयायिनः सारल्येन एव एतस्याः आध्यात्मिकोर्जायाः लाभं प्राप्तुं शक्नुवन्ति। अत्रान्तरे गृहमन्त्री पवित्रावशेषाणां प्रदर्शन्यां स्थापनं सौभाग्यप्रदं कथितवान्। तत्र हि कार्यक्रमं सम्बोधयन् केन्द्रीय गृहमन्त्री अमित शाहः लद्दाख स्थलं करुणा ज्ञानयोः वैश्विक प्रयोगशालात्वेन प्रतिपादितवान्। असौ दलाई लामा इत्येतस्य विचारान् उल्लिखन् कथितवान् यत् ज्ञानम् एव मुक्तिमार्गः अस्ति। अथ लद्दाख स्थलं सहस्राब्दिभ्यः ज्ञानमुक्तिमार्गपरं केन्द्रमवर्तत। लद्दाखस्य समृद्धरिक्थं वर्णयन् अमित शाहः स्थलमिदं बौद्धधर्मस्य वैश्विकप्रसारस्य मुख्याधारं कथितवान्। जब दलाई लामा यहाँ आते हैं तो कहते हैं ये भूमि केवल भौगोलिक भूमि नहीं है, ये भूमि बौद्ध संस्कृति की और करुणा की जीवंत प्रयोगशाला है। ये भूमि पर ज्ञान का संरक्षण भी हुआ, ये भूमि पर ज्ञान का संवर्धन भी हुआ। जब भी बौद्ध धर्म पर संकट आए, इस भूमि ने बुद्ध के उपदेश को संरक्षित करने का काम किया और जब शांति काल आया उसको संवर्धित किए हुए, संरक्षित किए हुए ज्ञान को आगे बढ़ाने का भी काम किया। पश्चिम बंगालस्य मुख्य निर्वाचनाधिकारी मनोज अग्रवालः गतदिने झाड़ग्रामे स्थापितस्य नियन्त्रणकक्षस्य निरीक्षणं कृतवान्।
असौ कथितवान् यत् मतगणना केन्द्रेषु कथमपि त्रुटेः सम्भावना नास्ति। तत्र निरीक्षणकेन्द्राणाम् अथ अन्यमाध्यमैः अहोरात्रं सम्बद्धासु गतिविधिषु दृष्टिः सन्धार्यते। बहिः स्थिताः जनाः अपि तत्र निरीक्षणकार्यं द्रष्टुं शक्नुवन्ति। सममेव पश्चिमबङ्गालस्य मुख्यनिर्वाचनाधिकारी निरीक्षणकक्षे त्रुटिपरकाः आरोपाः निराधाराः सन्ति इत्यपि उक्तवान्। भारतस्य सांस्कृतिकविविधतायाः अन्तर्गतं गतदिने राष्ट्रियराजधान्यां नवदिल्ल्यां पद्माडोरी इत्याख्यस्य विशिष्टकार्यक्रमस्य आयोजनम् अभवत्। एषः प्रक्षेपः अथ पूर्वोत्तरभारतस्य प्रबलतायाः मध्ये सांस्कृतिकत्वेन विराजते। पूर्वोत्तरक्षेत्रविकासमन्त्रालयस्य अन्तर्गतं नॉर्थ ईस्टर्न हैंडक्राफ्ट्स एंड हैंडलूम कॉर्पोरेशन इत्याख्येन कृता अस्ति। सिल्क इत्येतस्य चन्देरी शिल्पेन सह संयोजनमस्ति इति। उत्तराखंड राज्ये आदिकैलाश यात्रा समारब्धा अस्ति। तावत् पिथौरागढ़ जनपद प्रशासनेन अस्याः पवित्र यात्रा सर्वाः सज्जताः कृताः सन्ति। निर्धारित कार्यक्रमानुसारं पञ्जीकृतानां श्रद्धालूनां यात्रार्थं इन परमिट अर्थात् आधिकारिक यात्रा निवेदनमपि प्रकाशितमस्ति। एतन्मध्ये श्रद्धालूनां सुरक्षायै अथ सुविधायै अथ अभिकरणानि कार्येषु संलग्नानि सन्ति। यात्रामार्गे बन्धनानि विहितानि सन्ति प्रशासनेन। विदेशवार्तायां संयुक्तराज्यअमेरिकादेशस्य राष्ट्रपति डोनाल्ड ट्रम्प निर्णयः जातः। एतस्मिन् अवधौ संयुक्तराज्यअमेरिकादेशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ जर्मन चांसलर फ्रेडरिक उपरि वाक्प्रहारं कृतवान्। तस्मिन् क्रमे तावत् जर्मनी देशतः 5,000 संयुक्तराज्यामेरिकीयसैनिकानां प्रत्यावर्तनपरः आदेशः तत्र समागतः अस्ति। क्रीडावार्तायां भारतीयदलस्य थॉमस कप बैडमिंटन प्रतियोगितायाः उपान्त्यचक्रे प्रवेशः। प्रागुपान्त्यचक्रे भारतेन चीनी ताइपे इत्येतत् दलं 3-0 इत्यङ्कान्तरालेन पराजितम् अस्ति। प्रियाः वीक्षकाः, तत्र संस्कृतजगता सम्बद्धः वार्तावलीति कार्यक्रमः अद्य सायं 7:30 डीडी न्यूज़ वाहिन्याम् अत्रैव प्रसारितं स्यात्। एतस्य कार्यक्रमस्य पुनः प्रसारणं भवन्तः श्वः द्रष्टुं शक्नुवन्ति। पश्यन्तु एतत् सम्बद्धं प्रचारचलच्चित्रम्। समानी नवो हविषा जुहोमि। साइन 7.5 डिग्री हिमाद्र वेद भावनः 0.000010 के बीच में सिर्फ अंतर है। जो अभी का हमारा जानने वाला साइन 7.5 डिग्री है और उस जमाने का साइन 7.5 डिग्री है, उसमें इतनी सटीकता है। एतेन सहैव अधुना ज्ञापयन्तु शुभं भूयात्।